श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ चतुधशो अध्यायः श्री, श्री भगवानुवाचः परम्भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं मुनयः सर्वे परां सिद्धिमितो गताः यदमुपाश्रित्य मम साधर्म्यमागताः सर्वेऽपि नोपजायन्ते प्रलये न व्यथन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भन्दधाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयो निशिकौन्तेयमूर्तयः सम्भवन्ति आ तासां ब्रह्ममहद्योनिरहं बीजप्रदप्पिता सत्वं रजस्तमयिति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहि न तत्र सत्वन्निर्मलत्वात् प्रकाशकमनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्त्वज्ञानजंविद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्वं सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमावृत्यतु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्त्वं तमश्चैव तमस्त्वं रजस्तथा सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञाने यदा तदा विद्यात् विवृद्धं सत्वमित्युता। लोभः